శంకరాచార్యమధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. నారాయణం పద్మభువం వసిష్ఠం శక్తిం చ తత్పుత్ర పరాశరం చ వ్యాసం శుకం గౌడపదం మహాంతం గోవింద యోగీంద్ర మథాస్య శిష్యం. శ్రీ శంకరాచార్య మథాస్య పద్మపాదం చ హస్తామలకం చ శిష్యం. తం తోటకం వార్తికకారమణ్యాన్ అస్మద్గురూన్ సంతతమానతోస్మి. శృతిస్మృతిపురాణానామాలయం కరుణాలయం నమామి భగవత్పాదశంకరం లోకశంకరం. యదవిద్యావిలాసేన భూతభౌతికసృష్టయః తం నౌమి పరమాత్మానం సచ్చిదానందవిగ్రహం. శంకరం శంకరాచార్యం కేశవం బాదరాయణం సూత్రభాష్యకృతౌ వందే భగవంతౌ పునః పునః. ఆత్రేయమూలాం కరపాత్రభిక్షుభకీంద్రయోగీ జయలక్ష్మీమధ్యాం శ్రీ సచ్చిదానంద పదావసానాం వందే గురూత్తం సపరంపరాం తాం. ద్రాం బీజాక్షర సంపుటీకరణ దత్తాత్రేయ చిద్రూపిణిన్ ఐం బీజ ప్రతినాద గానలహరీ వ్యాహారి యోగీంద్రునిన్ క్లీం బీజాదృత సౌసహస్రదళ వాగ్గేయార్ఘ్యవాగీషునిన్ సాంబున్ శ్రీజయలక్ష్మి మాతృతనయున్ సాష్టాంగమర్పించదన్. సతతమభయశీలం సాత్వికత్వాభిగమ్యం మతికుహర నివాసం మాననీయాత్మయోగం గుణిగణనిధి ముఖ్యం గాయకాకంఠమంత్రం భజ గణపతినాథం సచ్చిదానందరూపం. శంకర భగవత్పాదులు రచించిన స్తోత్రవాంగ్మయంలో శివానందలహరికి ప్రత్యేక స్థానం ఉంది. ఈ కావ్య పఠనం పరమపూజ్య దత్తపీఠాధిపతి యోగిరాజ అవధూత శ్రీ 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 గణపతి సచ్చిదానంద స్వామీజీ వారి పాదపద్మములకు అంకితం చేస్తున్న స్వరపుష్పం. మోక్ష సాధనోపాయాలు అనేకం అని మహర్షులు చెప్పారు. వాటిలో అనన్య భక్తిని మించినది వేరొకటి లేదని భగవత్పాదులు శివానందలహరిలో ఉపదేశించారు. ఆచార్యస్వామి లోకానికి అనుగ్రహించిన ఉత్తమ ప్రబోధ గ్రంథం శివానందలహరి. ఇది సాధకులకు జీవబ్రహ్మైక్య తత్వబోధకం, ముముక్షువులకు మోక్ష మార్గ నిర్దేశకం, జనావళికి భక్తి మార్గ ప్రచోదకం. శంకర భగవత్పాదులు తాత్వికుడిగా, కవిగా, భక్తుడిగా, స్నేహితుడిగా, సేవకుడిగా జగత్పితరులైన పార్వతీ పరమేశ్వరులతో తమ అభేదాన్ని రమణీయంగా చిత్రీకరించిన కావ్యరత్నం శివానందలహరి. జై గురుదత్త. కళాభ్యాం చూడాలంకృత శశికళాభ్యాం
निजतपःफलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोकत्रिभुवन शिवाभ्यां हृदि पुनर्भवाभ्यामानन्दस्फुरदनुभवाभ्यां नतिरियम् गळन्ती शम्भो त्वच्चरितसरित किल्बिषरजो दळन्ती धीकुल्या सरणिषु पतन्ती विजयताम् दिशन्ती संसारभ्रमणपरितापोपशमनम् वसन्ती मच्चेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलतुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदाः न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनामपि निकटभाजामसुलभम् चिरं याचे शम्भो शिव तव पदाम्भोज भजनम् स्मृतौ शास्त्रे वैद्ये शकुन कविता गान पठितौ पुराणे मन्त्रे वा स्तुति नटन हास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथित कृपया पालय विभो घटो वा मृत्पिण्डोऽप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनम् वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वचस्तोत्रफणितौ करश्चाभ्यर्चायां श्रुतिरपि कथाकर्णनविधौ तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः यथा बुद्धिः सुक्तौ रजतमिति काचास्मनिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलम् तथा देवभ्रान्त्या भजति भवदन्यं जडजनो महादेवेशं त्वां मनसि च नमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः समर्प्यैकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो नरत्वं देवत्वं नगवन मृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननम् स
सदा त्वत्पादाब्ज स्मरण परमानन्दलहरी विहारासक्तं चेद्धृदयम् इह किं तेन वपुषा वटुर्वा गेही वा यतिरपि जटी वा तदितरो जनो वा यः कश्चित् भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसते किं वद फलम् सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम् मदन्यः को दीनस्तव कृपणरक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुत्वं दीनानां खलु परमबन्धुः पशुपते प्रमुक्षोऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्यास्सि मदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्रं करनकमुखेनैव लुलितम् विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशद कृपया भाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगळं कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पानां श्रेणिः निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यं तव शिव मदाशा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशा दुराशा भूयिष्ठे दुरधिपगृहद्वारकटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं
प्रीतिश्चेत्तव शिव कृतार्था खलु वयम् सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशाशाखा स्वटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवस सन्मार्गघटितां स्मरारे मच्चेतस्फुटपटकुटीं प्राप्य विशदां जय स्वामिन् शक्त्या सह शिवगणैः सेवित विभो प्रणोभाद्यैरर्थाहरणपरतन्त्रोधरिगृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपति इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपाम् करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्या फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमुर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः सवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केळीभिः मदकलमहोक्षस्य ककुदी स्थितं नीलग्रीवं त्रिणयनमुमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशुं कदा वा त्वां दृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्माद्यैर्मुदमनुभविष्यामि हृदये करस्थे हेमाद्रौ गिरिश निकटस्थे धनपतौ गृहस्थे स्वर्भूजामरसुरपि चिन्तामणिगणे शिरस्थे सीतांसौ चरणयुगलस्थेऽखिलशुभे कमर्थं दास्येऽहं भवतु भवदर्थं मम मनः सारूप्यं तव पूजने शिव महादेवेति संकीर्तने सामीप्यम् शिवभक्तितुर्यजनता साङ्गत्य सम्भाषणे सालोक्यम्
सचराचरात्मकतनुध्याने भवानीपते सायुज्यम् मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्। त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहम्। त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो। दीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थिताम्। शम्भो लोकगुरो मदीय मनसः सौख्योपदेशं कुरु। वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता। गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता। पात्रे काञ्चन गर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषाम्। करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरु। नालं वा परमोपकारकमिदं त्वेकं पशूनां पते। पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुम्। सर्वामर्च्य पलायनौषधमतिज्वालाकरं भीकरम्। निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया। ज्वालोग्रः सकलामरातिभयदः श्वेडः कथं वा त्वया दृष्टः। किञ्च करे धृतः करतले किं पक्वजम्बूफलम्। जिह्वायां निहितश्च सिद्धकुटिका वा कण्ठदेशे धृतः। किं ते नीलमणिर्विभूषणमयम् शम्भो महात्मन् वद। नालं वा सकृदेव देव भवतः सेवा नतिर्वानुतिः। पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशा। स्वामिन् अस्थिरदेवतानुसरणायासेन किं लभ्यते। का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा। किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवद्धैर्यं च। ईदृशमात्मनस्थितिरियं चान्यैः कथं लभ्यते। भ्रस्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयं पश्यन् निर्भय एक एव विहरत्यानन्दसान्द्रो भवान्। योगक्षेमधुरन्धरस्य सकलश्रेयप्रदोद्योगिनो। दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया। शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम्। भक्तो भक्तिगुणावृते मुदमृतापूर्णे प्रसन्ने मनःकुम्भे।
साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलं सत्वं मन्त्रमुदीरयन् निज शरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायाम्बुधिमादरेण सुमनः सङ्घाः समुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तर रमा सौभाग्यमातन्वते प्राक् पुण्याचलमर्गदर्शितसुधामूर्तिः प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णः समो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिः सदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम् कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः ज्ञानानन्त्यमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचोघटेन कविताकुल्योपकुल्याक्रमैरानीतैश्च सदा शिवस्य चरिताम्भोरासि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेश भीतिः कुतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जयस्तोत्रध्याननतिप्रदक्षिणसपर्यालोकनाकर्णने जिह्वा चित्तशिरोङ्घ्रिहस्तनयनस्रोत्रैरहं प्रार्थितः मामाज्ञापय तन्निरूपय मुहुर्मामेव मामेव च गाम्भीर्यं परिखापदं घनधृतिप्राकारः उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रियचयोद्वाराणि देहस्थितः विद्यावस्तु समृद्धिरित्यखिलसामग्री समेते सदा दुर्गातिप्रिय देवा मामकमनो दुर्गे निवासं कुरु मा गच्छस्वमितस्ततो गिरिश भो मय्येव वासं कुरु स्वामिन् आदिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगाः मदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचितालाभं च सम्प्राप्स्यसि करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डनोत्सजन्तुः गिरिशो विशदाकुतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोऽभि छन्दस्साखिशिखन्वितैर्द्विजवरैः संसेविते शाश्वते
सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमण्यैरलम् नित्यं शङ्करपादपद्मयुगळी नीडे विहारं कुरु आकीर्णेन कराजिकान्तिविभवैरुद्यत्सुधावैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनि हृदारामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवाळश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाश्च सद्वासनाः ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं कलुषहृत्सद्वासनाविष्कृतम् शम्भुध्यानसरोवरं व्रज मनोहंसावतंसा स्थिरम् किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्भोजालवालान्विता स्थैर्योपग्रमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीमाक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भ विजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत्सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम् भृङ्गीच्छा नटनोत्कटः करिमदग्राही पुरन्माधवाह्लादो नादयुतो महासितवपुः पञ्चेषु नाचादृतः सत्पक्षस्सु मनोवनेषु स पुनः साक्षान्मदीये मनोराजीवे भ्रमराधिपो विहरताम् श्रीशैलवासी विभुः कारुण्यामृतवर्षिणम् घनविपद्ग्रीष्मच्छिदाकर्मठम् विद्यासस्य फलोदयाय सुमनः संसेव्यम् इच्छाकृतिम् हृद्यद्भक्तमयूरम् अद्रिनिलयम् चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धरा सदा त्वां मे मनश्चातकः आकाशेन शिखी
समस्तफणिनां नेत्रा कलापी सतानुग्राहि प्रणवोपदेश निनदैः केकीति योगियते श्यामां शैलसमुद्भवां गणरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे। सन्ध्याघर्मदिनच्ययो हरिकराघातप्रभूतानकध्वानो वारिदगर्जितं दिविषदां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पविततिर्वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे। आद्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिः सुरगणैर्गेयाय मायाविने सम्यक् ताण्डवसम्भ्रमाय जटिने ध्येयं नतिशम्भवे। नित्याय त्रिगुणात्मने पुरजिते कात्यायनी प्रेयसे सत्यायादिकुटुम्बिने मुनिमनःप्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकलाम्नायान्तसञ्चारिणे सायं ताण्डवसम्भ्रमाय जटिने सेयं नतिशम्भवे। नित्यं स्वोदरपोषणाय सकलानुद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो। मज्जन्मान्तरपुण्यपाकफलतस्त्वं सर्वान्तरस्तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्म्यहम्। एको वारिजबन्धवः क्षितिनभो व्याप्तं तमोमण्डलं भित्त्वा लोचनगोचरोऽसि भवति त्वं कोटिसूर्यप्रभः वेद्यः किं न भवस्यहो। घनतरं कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो। गौरीनाथ भवत्पदब्जयुगलं कैवल्यसौख्यप्रदम्। रोधस्थो यहृतः श्रमेण पथिकश्छायां तरोः
वृष्टितो भीतस्वस्थगृहं गृहस्थमतिथिः दीनप्रभुं धार्मिकम् दीपं संतमसाकुलश्च शिखिनं सीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्भोरुहम् अंकोलं निजबीजसन्ततिः अयस्कान्तोपलं सूचिका साध्वी नैजविभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरुच्युच्यते आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतश्छादनं वाचा शङ्खमुखस्थितैश्च जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षाम् भवद्भावनापर्यङ्के विनिवेश्य भक्तिजननी भक्तार्पकं रक्षति मार्गावर्तितपादुका पशुपतेरङ्गस्य कूर्च्यायते गण्डूषाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किं न करोत्यहो वनचरो भक्तावतंसायते वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनं नमः सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वतः निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृताश्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनम् तस्येह किं दुर्लभम् क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितम् तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोषबाष्पपूरस्फुटपुलकङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षिसेव्यमानां परमसदाशिवभावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावहन्तीं
प्रदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेका। जडता पशुता कलंकिता कुटिलचरत्वञ्च नास्ति मयि देव। अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम्। अरहसि रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभप्रसन्नमूर्तिः। अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति। आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः शिवस्मरणबाणगणैरमोघैः निर्जिच्य किल्बिषरिपून् विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराज्यलक्ष्मी। ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशं भित्त्वा महाबलिभिरीश्वर नाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिव ते कृतार्थाः। भूदारतामुदवहद्यदपेक्षया श्रीभूदार एव किमतः सुमते लभस्व। केदारमाकलितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य। आशापाशक्लेशदुर्वासनादि भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दं चेतः पेटीं वासितां मे तनोतु। कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यम् चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगतां वृषभाधिरूढा। भक्तिर्महेश पदपुष्करमावसन्ती कादम्बिनीव कुरुते परितोषवर्षम्। सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्म सस्यमखिलं सफलं च नान्यत्। बुद्धिस्थिरा भवितुमीश्वरपादपद्मसक्ता वधूर्विरहणीव सदा स्मरन्ति। सद्भावना स्मरण दर्शन कीर्तनादि सम्मोहितेव शिवमन्त्रजपेन विंते। सदुपचार विधिष्वनुबोधितां सविनयां सुहृदं समुपस्थितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव। नित्यं योगी मनः सरोजदल संचारक्षमस्वक्रमः शंभो तेन कथं कठोर यमराद्वक्षकवाटक्षतिः। अत्यन्तं मृदुलं
त्वदङ्घ्रियुगळं हा मे मनश्चिन्तयेत्येतत् लोचनगोचरं कुरु विभो हस्तेन संवाहये। एष्यत्येष जनिं मनोस्य कठिनं तस्मिन्नटानीति मद्रक्षायै गिरिसिंनि कोमलपदन्यासः पुराप्यासितः नो चेत् दिव्यगृहान्तरेषु सुमनस्तल्पेषु वेद्यादिषु प्रायः सत्सु शिलातलेषु नटनम् शम्भो किमर्थं तव। कञ्चित् कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चित् ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चिदवेक्षणैश्च नुतिभिः कञ्चित् दशामीदृशीः यः प्राप्नोति मुदा त्वदर्चितमनाः जीवन् स मुक्तः खलु। बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमार्यापते घोनित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादेन यनर्पणं च कृतवान् तद्देहभागो हरिः पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः। जननमृत्युयुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते य इह परमसौख्यं ते हि धन्याः लभन्ते। शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्यां बुद्धिकन्यां प्रदास्ये। सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदयगेहे सर्वदा संवसत्वम्। जलधिमथनदक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धप्रवीणः अशनकुसुमभूषा वस्त्रमुख्यां सपर्यां कथय कथमहं ते कल्पयानीन्दुमौले। द्रव्यसमृद्धयो विरचिता पूजां कथं कुर्महे पक्षित्वं न च वा किटित्वमपि न प्राप्तं मया दुर्लभम्। जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा। अशनं फणीकलापो वसनं चर्म च वहनं महोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि। यदा कृताम्भोनिधिसेतुबन्धनः करः
स्थलाधकृतपर्वताधिपः भवानि ते लङ्कितपद्मसम्भवः सदा शिवार्चास्तव भावनक्षमः नतिभिर्नुतिभिः स्वमीश पूजाविधिभिर्ध्यानसमाधिभिर्न तुष्टः धनुषा मुसलेन चास्मभिर्वा वद ते प्रीतिकरं तथा करोमि वचसा चरितं वदामि शम्भोः अहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तेर्भाजनं राजमौळे दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्य दुःख दुरहंकृति दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरीश मामिह समुद्धर सत्कटाक्षैः सोमकलाधरमौळौ कोमलकनकन्धरे महामहसि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमता सारसना ते नयने तावेव करौ स एव कृतकृत्यः या ये यौ यो भर्गं वदति ईक्षेते सदार्चतः स्मरति अति मृदुलौ मम चरणौ अति कठिनं ते मनो भवानीशा इति विचिकित्सां संत्यज शिव कथमासीत् गिरौ तथा प्रवेशः धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहर चरणालाने हृदयमदेभं बधान चिद्यन्त्रैः प्रचरत्यभितः प्रगल्भवृत्त्या मदवादेश मनःकरी गरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्थाणुपदं दृढं नयामि सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषामुपगत विनयां द्योतमानार्थलेखां कल्याणीं देवा गौरी प्रिया मम कविता कन्यकां त्वं गृहाण इदं ते युक्तं वा परमशिव
कारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरो दर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः। स्तोत्रेणालमहं प्रवच्मि नमृषा देवा विरिञ्चादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्याग्र्यविचारणप्रकरणे धानाथुषस्तो भवद्धूताः त्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवका।